अथ सप्तषष्टितमः सर्गः। लङ्घनावष्ठम्भः। संस्तूयमानो हनुमान् व्यवर्धत महाबलः समाविद्य चलाङ्गूलं हर्षाच्च बलमेयुवान्। संस्तूयमानो हनुमान् व्यवर्धत महाबलः समाविद्य चलाङ्गूलं हर्षाच्च बलमेयुवान्। तस्य संस्तूयमानस्य वृद्धैर्वानरपुङ्गवैः तेजसा पूर्यमाणस्य रूपमासीदनुत्तमम्। यथा विजृम्भते सिंहो विवृद्धो गिरिगह्वरे मारुतस्य उरसः पुत्रं तथा सम्प्रति झिम्रते। तं दृष्ट्वा जृम्भमाणन्ते क्रमितं शतयोजनं वीर्येणापूर्यमाणं च सहसा वानरोत्तमाः। सहसा शोकमुत्सृज्य प्रहर्षेण समन्विताः विनेदुस्तुष्टुवश्चापि हनुमन्तं महाबलम्। प्रविष्टा विस्मिताश्चैव वीक्षन्ते स्म समन्ततः त्रिविक्रमकृतोत्साहं नारायणमिव प्रजाः। अशोभतमुखं तस्य जृम्भमाणस्य धीमतः अम्बरीषमिवादीप्तं विधूमैव पावकः। हरिणामुत्थितो मध्यात् सम्प्रहृष्टतनूरुहः अभिवाद्य हरेन् वृद्धान् हनुमान् यदमब्रवीत्। अरुजत् पर्वताग्राणि हुताशनसखोनिलः बलवानप्रमेयश्च वायुराकाशगोचरः। तस्याहं शीघ्रवेगस्य शीघ्रगस्य महात्मनः मारुतस्य उरसः पुत्रः प्लवने नास्ति मत्समः। उत्सहेयं हि विस्तीर्णम् आलिखन्तमिवाम्बरं मेरं गिरिमसङ्गेन परिगन्तुं सहस्रशः। बाहुवेगप्रणुन्नेन सागरेणाहमुत्सके समाप्लावयितुं लोकं सपर्वतनदीह्रदम्। ममोर्जङ्गावेगेन भविष्यति समुत्थितः समुच्चितमहाग्राहः समुद्रो वरुणालयः। पन्नगाशनमाकाशे पतन्तं पक्षिसेविते वैनतेयमहं शक्तः परिगन्तुं सहस्रशः। उदयात् प्रस्थितं वापि ज्वलन्तं रश्मिमालिनम् अनस्तमितमादित्यम् अभिगन्तुं समुत्सहे। ततो भूमिमसंस्पृश्य पुनरागन्तुमुत्सहे प्रवेगेनैव महतां भीमेन प्लवगर्षभोऽहम्। उत्सहेयमतिक्रान्तं सर्वानाकाशगोचरान् सागरं क्षोभयिष्यामि धारयिष्यामि मेदिनीं। पर्वतान् कम्पयिष्यामि प्लवमानः प्लवङ्गमोऽहं हरिष्याम्योरुवेगेन प्लवमानो महार्णवम्। लतानां विविधं पुष्पं पादपानां च सर्वशः अनुयास्यति ममाद्य प्लवमानं विहाय सा। भविष्यति हि मे पन्तोऽहं स्वातेः पन्ता इव अम्बरे चरन्तं घोरमाकाशम् उत्पतिष्यन्तमेव वाम्। द्रक्ष्यन्ति निपतन्तं च सर्वभूतानि वानरोऽहं महामेघप्रतीकाशं मां च द्रक्षत वानराः। दिवमावृत्य गच्छन्तं
ग्रसमानमिवाम्बरं विदमिष्यामि जीमूतान् कम्पयिष्यामि पर्वतान् सागरं क्षोभयिष्यामि प्लवमानः समाहितः वैनतेयस्य सा शक्तिर्मम वा मारुतस्य वा ऋते सुपर्णराजानं मारुतं वा महाजवं न तद्भूतं प्रपश्यामि यन्मां प्लुतमनुव्रजेत् निमेषान्तरमात्रेण निरालम्बनमम्बरं सहसा निपतिष्यामि गणाद्विद्युदिवोत्थितो भविष्यति मे रूपं प्लवमानस्य सागरे विष्णोर्विक्रममाणस्य पुरात्रेन् विक्रमाणि वां बुद्ध्या चाहं प्रपश्यामि मनश्चेष्टा च मे तथा अहं रक्षामि वैदेही प्रमोदध्वं प्लवङ्गमोऽहम् मारुतस्य समो वेगे गरुडस्य समो जवे अयुतं योजनानान्तो गमिष्यामीति मे मतिः वासवस्य स वज्रस्य ब्रह्मणो वा स्वयंभुवः विक्रम्य सहसा हस्ताद् अमृतं तदिहानये लङ्कां वापि समुत्क्षिप्य गच्छेयमिति मे मतिः तमेवं वानरश्रेष्ठं गच्छन्तममितौजसम् प्रहृष्टाहरयस्तत्र समुदैक्षन्त विस्मितोः तस्य तद्वचनं श्रुत्वा ज्ञातीनां शोकनाशनम् उवाच परिसंहृष्टो जाम्बवान् हरिसत्तमं वीरकेसरिणः पुत्र हनुमन् मारुतात्मजः ज्ञातीनां विपुलः शोक त्वया तात विनाशितः तव कल्याणरुचयः कपिमुख्याः समागताः मङ्गलं कार्यसिद्ध्यर्थं करिष्यन्ति समाहिताः ऋषीणां च प्रसादेन कपिवृद्धमतेन च गुरूणां च प्रसादेन प्लवस्वत्वं महार्णवं स्थास्यामश्चैकपादेन यावदागमनं तव त्वद्गतानि च सर्वेषां जीवितानि वनौकसां ततस्तु हरिशार्दूल तानुवाच वनौकसः नेयं मम महीवेगं लङ्घने दारयिष्यति एतानीह नगस्यास्य शिलासङ्कटशालिनः शिखराणि महेन्द्रस्य स्थिराणि च महान्ति च येषु वेगं करिष्यामि महेन्द्रशिखरेष्वहम् नानाद्रुमविकीर्णेषु धातुनिश्यन्दशोभिषु एतानि मम निष्पेषं पादयोः प्लवताम्बराः प्लवतोद्धारयिष्यन्ति योजनानाम्यतशतं ततस्तं मारुतप्रख्यः स हरिर्मारुतात्मजः आरुरोह नगश्रेष्ठं महेन्द्रमरिमर्दनः वृतं नानाविधैर्वृक्षैर्मृगसेवितशाद्वलम् लताकुसुमसम्बाधं नित्यपुष्पफलद्रुमं सिंहशार्दूलचरितं मत्तमातङ्गसेवितं मत्तद्विजगणोद्गुष्टं सलिलोत्पीडसङ्कुलं महद्भिरुत्थितं शृङ्गै महेन्द्रं सुमहाबलः विचचार हरिश्रेष्ठो महेन्द्रसमविक्रमः पादाभ्यां पीडितस्तेन महाशैलो महात्मनः
ररासा सिंहाभिहतो महान्मत्त इव द्विपः मुमोच सलिलोत्पीडान् विप्रकीर्णशिलोच्चयः मित्रस्तमृगमातङ्गः प्रकम्पितमहाद्रुमः नागगन्धर्वमिथुनैः पानसंसर्गकर्कशैः उत्पतद्भिश्च विहगैः विद्याधरगणैरपि त्यज्यमानमहासानुः सन्निलेन महोरगः चलशृङ्गशिलोद्घात तदा भूत्स महागिरिः निःश्वसद्भिस्तदा तैस्तो भुजङ्गैरर्धनिःसृतैः स पताक इवा भाति सा तदा धरणीधरः ऋषिभिस्त्राससम्भ्रान्तैः त्यज्यमानशिलोच्चयः सीदन्महति कान्तारे सार्थहीन इवाद्वगः स वेगवान् वेगसमाहितात्मा हरिप्रवीरः परवीरहन्ता मनस्समाधाय महानुभावो जगामलङ्कां मनसा मनस्वी स वेगवान् वेगसमाहितात्मा हरिप्रवीरः हरिवीरहन्ता मनस्समाधाय महानुभावो जगामलङ्कां मनसा मनस्वी। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां किष्किन्धाकाण्डे सप्तषष्टितमः सर्गः। श्री सीतालक्ष्मणभरतशत्रुघ्नहनुमत्समेत श्रीरामचन्द्रपरब्रह्मणे नमः। ॐ सुग्रीवादियुतं श्रीशं भस्माङ्गावृतमीश्वरं महेश्वरसमं ध्यायेत् किष्किन्धाकाण्ड उत्तमे। सुग्रीवादियुतं श्रीशं भस्माङ्गावृतमीश्वरं महेश्वरसमं ध्यायेत् किष्किन्धाकाण्ड उत्तमे।